चक्षुसुते शरदत्त इव श्रिया तमाह प्राञ्जलिं भूयः स योगी नृपनन्दनम्। एष खड्गो मया दत्तः तपो मन्त्रानुभावितः शितधारमिमं खड्गं यस्मै दर्शयसि स्फुटं स सद्यो म्रियते शत्रुः साक्षान् मृत्युरपि स्वयम्। अस्य शङ्खस्य निर्हादं ये शृण्वन्ति तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतनाः। खड्गशङ्खाविमौ दिव्यौ परसैन्यविनाशनौ आत्मसैन्येषु अपक्षाणां शौर्यतेजो विवर्धनौ। एतयोश्च प्रभावेन।